इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नीतीश भारद्वाजः। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रधानमन्त्री सिकन्दराबादतः विशाखापट्टनमिति मार्ग संयोजकं वन्दे भारत एक्सप्रेस रेलयानं हरितध्वज प्रदर्शन पुरस्सरं समारब्धवान्। वन्दे भारत एक्सप्रेस इति रेलयानं नवभारतस्य क्षमतायाः प्रतीकत्वेन अस्ति। भाजपा दलस्य राष्ट्रीय कार्यकारिणी सम्मेलनं श्वः नवदिल्ल्याम् आरप्स्यते। द्विदिवसीये अस्मिन् सम्मेलने प्रधानमन्त्री नरेन्द्र मोदी, भाजपा दलस्य राष्ट्रियाध्यक्षः जगत प्रकाश नड्डा, गृहमन्त्री अमित शाहः, केन्द्रीय मन्त्रिणः, प्रधानमन्त्री मोदी मंगलवासरे सम्मेलनस्य समापन सत्रं सम्बोधयिष्यति। नेपालस्य पश्चिम क्षेत्रे पोखरायां येति एयरलाइन्स समवायस्य विमान दुर्घटनाग्रस्तं संजातम्, यत्र चत्वारिंशत् जनाः मृत्युमुपगताः। विमानमिदं प्रातः दशवादने त्रिभुवन अन्ताराष्ट्रिय विमानापत्तनस्थलात् उड्डयनं समारब्धवत्। अथ रविवासरे प्रातः नेपाल वातावरणे प्रतिकूलत्वात् अतिवृष्टिकारणाच्च इयं दुर्घटना दुरापन्ना। प्रधानमन्त्रिणा नरेन्द्रमोदिना सर्वेभ्यः सैन्यकर्मिभ्यः पूर्वसैनिकेभ्यः तेषां परिवारेभ्यश्च शुभकामनाः प्रदत्ताः। श्रीमोदिना कथितं यत् प्रत्येकमपि भारतीयः सर्वदैव सैनिकान् प्रति कृतज्ञता अभावं संधारयति, गौरवं चापि अनुभवति। अपि च भारत श्रीलंका दलयोः मध्ये तृतीया एकदिवसीया क्रिकेट स्पर्धा अद्य सम्पन्ना। एतस्यां स्पर्धायां श्रीलंका दलं समक्षं एकनवत्युत्तर त्रिशत धावनांकनां लक्ष्यः भारतेन स्थापितः। शुभमन गिलः, विराट कोहली च शतकं विधाय अंकान् समेधितवन्तौ। सम्प्रति वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्र मोदिना सर्वेभ्यः सैन्यकर्मिभ्यः पूर्वसैनिकेभ्यः तेषां परिवारेभ्यश्च शुभकामनाः प्रदत्ताः। श्रीमोदिना कथितं यत् प्रत्येकमपि भारतीयः सर्वदैव सैनिकान् प्रति कृतज्ञता भावं संधारयति, गौरवं चापि अनुभवति। प्रधानमन्त्रिणा उक्तं यत् सैनिकैः सर्वदा एव देशरक्षा विहिता, संकटसमये सेवार्थं व्यापकरूपेण ते प्रशंसार्हाः सन्ति। प्रधानमन्त्री नरेन्द्रमोदी अद्य प्रोक्तवान् यत् वन्दे भारत एक्सप्रेस इति रेलयानं नवभारतस्य क्षमतायाः प्रतीकत्वेन अस्ति, यद्धि तीव्रगत्या परिवर्तमाने देशे साहाय्यकं सेत्स्यति। प्रधानमन्त्री श्रीमोदी सिकन्दराबादतः विशाखापट्टनमिति मार्ग संयोजकं वन्दे भारत एक्सप्रेस रेलयानं हरितध्वज प्रदर्शन पुरस्सरं समारब्धवान्। अत्र कार्यक्रमे सः दृश्य श्रव्य तन्त्र माध्यमेन सहभागं कृतवान्। प्रधानमन्त्रिणा उक्तं यत् अत्र मार्गे संचाल्यमानेन रेल सेवा सौविध्येन जीवनयापनं सरलं भविष्यति, पर्यटनक्षेत्रं सुदृढं भविष्यति, अर्थव्यवस्थायां चापि लाभः आपत्स्यते। तेनोक्तं यत् वन्दे भारत एक्सप्रेस रेलयानं सांस्कृतिक रूपेण वैविध्यं भजमानयोः तेलंगानां आन्ध्रप्रदेश राज्ययोः परस्परं संयोजयति। प्रधानमन्त्रिणा उक्तं यत् गतेषु कतिपय वर्षेषु सप्त वन्दे भारत रेलयानानि 23 लक्ष किलोमीटर मितस्य यात्रां विहितवन्ति, अथ 40 लक्ष यात्रिणः यात्रां कृतवन्तः। रेलविभागस्य वित्तसंकल्पनापत्रमपि पूर्वापेक्षया विवर्ध्य 3,000 कोटि रूप्यकाणि अभवत्। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयं आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एयर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। नेपालस्य पश्चिमक्षेत्रे पोखरायां येति एयरलाइन्स समवायस्य विमानं दुर्घटनाग्रस्तं संजातम्, यत्र 62 जनाः मृत्युमुपगताः।
विमानमिदं प्रातः दशवादने त्रिभुवन अन्ताराष्ट्रिय विमानापत्तनस्थलात् उड्डयनं समारब्धवत्। अत रविवासरे प्रातः नेपाले वातावरण प्रतिकूलत्वात् अतिवृष्टिकारणात् च इयं दुर्घटना दुरापन्ना। अत्र विमाने अष्टषष्टि यात्रिणः स्थिताः आसन्। यद्धि कास्की जनपदस्य पोखरा विमानपत्तनस्थलात् सार्धैक किलोमीटरमितं दूरं दुर्घटनाग्रस्तं जातम्। मृतकेष् चत्वारिंशत् जनेष् षड् बालकाः, पञ्च भारतीयाः अपि च पञ्चदश वैदेशिकाः आसन्। आपदुद्धार कार्याणि नैरन्तर्येण तत्र अनुवर्तन्ते। नेपालस्य प्रधानमन्त्री पुष्पकमलदहल प्रचण्डः एतां दुर्घटनाम् आलक्ष्य दुःखं प्रकटितवान्। भाजपादलस्य राष्ट्रिय कार्यकारिणी सम्मेलनं श्वः नवदिल्ल्याम् आरप्स्यते। द्विदिवसीये अस्मिन् सम्मेलने प्रधानमन्त्री नरेन्द्रमोदी, भाजपादलस्य राष्ट्रियाध्यक्षः जगतप्रकाशनड्डाः, गृहमन्त्री अमितशाहः, केन्द्रीयमन्त्रिणः, भाजपादलशासितराज्यानां मुख्यमन्त्रिणः, दलस्य अन्ये वरिष्ठनेतारः सम्मेलिताः भविष्यन्ति। प्रधानमन्त्री मोदी मंगलवासरे सम्मेलनस्य समापनसत्रं सम्बोधयिष्यति। अद्य अशेषेऽपि देशे मकरसंक्रान्ति, माघ बिह, पोंगल इति एतानि पर्वाणि सर्वैः अतीव हर्षोल्लासेन आमान्यन्ते। उत्तरप्रदेशे अतिशैत्येऽपि मकरसंक्रान्त्यवसरे सहस्रशः श्रद्धालवः पवित्रनदीष् स्नानम् आचरितवन्तः। अस्मिन् अवसरे प्रधानमन्त्री नरेन्द्रमोदी देशवासिभ्यः शुभाशंसनाः प्रकटितवान्। श्रीमोदी अपि सुखं कामयन् उक्तवान् यत् सर्वेषां जीवनम् आनन्दमयं भूयात्। प्रधानमन्त्री मोदी पोंगलोत्सवोपलक्ष्ये विश्वे तमिलजनान् शुभाशंसितवान्। रक्षामन्त्री राजनाथसिंहः अकथयत् यत् देशः आत्मनिर्भरतायाः दिशि प्रगतिपथं गच्छति, अतः वार्ता प्रसारकः अस्मिन् सहयोगित्वेन भाव्यम्। राष्ट्रिय स्वयंसेवक संघद्वारा प्रकाशितस्य साप्ताहिक पत्रिका पांचजन्यस्य वर्षाणां पूर्त्यवसरे तेन प्रतिपादितं यत् वार्ता प्रसारकैः देशेन सह दृढतया स्थातव्यम्। अस्मिन्नेव कार्यक्रमे केन्द्रीय सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः बोधितवान् यत् कानिचन अन्ताराष्ट्रिय समाचार पत्राणि भारतं विरुध्य अभियानी कुर्वन्तः सन्ति। निर्वाचनायोगेन दूरस्थ मतदान यन्त्रस्य प्रदर्शनाय चर्चयितुं च सर्वेषां राष्ट्रिय दलानां अध्यक्षाः महासचिवाः आहूताः। अस्यां संगोष्ठ्यां प्राविधिक विशेषज्ञ समितेः सदस्याः उपस्थिताः भविष्यन्ति। निर्वाचनायोगेन बहुक्षेत्रीय विद्युत मतदान यन्त्राणि उपयोगार्थं प्रवासिनां कृते दूरस्थ मतदान यन्त्राणां प्रस्तावः प्रदत्तः। अनेन पदक्षेपेण सामाजिक परिवर्तनं सम्भाव्यते। भारत श्रीलंका दलयोः मध्ये तृतीया एकदिवसीय क्रिकेट स्पर्धा अद्य तिरुवनन्तपुरे क्रीड्यते। एतस्यां स्पर्धायां श्रीलंका दल विरुद्धं एकनवत्युत्तर त्रिशत धावनांकानां लक्ष्यः भारतेन स्थापितः। शुभमन गिलः, विराट कोहली च शतकं विधाय अंकान् समेधितवन्तौ। भारतीयदलं कोलकातायां गुवाहाट्यां च स्पर्धां विजित्य श्रृंखलां स्वनाम कृतवन्। जगतः सुदीर्घतमः महानौका इत्याख्य नदी क्रूज एमवी गंगाविलासः बिहारराज्ये स्थितः अस्ति। गंगाविलासस्य प्रथमं तावत् यात्रायां स्विट्जरलैण्ड देशस्य द्वात्रिंशत् पर्यटकाः सन्ति, ये हि वाराणसीतः डिब्रूगढ़ यात्रायाः आनन्दे निमग्नाः सन्ति। क्रूज इत्येषा महानौका गतरात्रौ सायं बक्सर स्थलं सम्प्राप्तवती, आरात्रं तत्रैव स्थिता। आकाशवाण्याः वार्ताहरः सूचितवान् यत् यात्रिणः अद्य बक्सरस्य विभिन्नानां स्थलानां भ्रमणं कृतवन्तः। पर्यटकाः तत्र युद्धस्मारकम् अथ सीताराम उपाध्याय संग्रहालयम् अपि गतवन्तः। तदनन्तरं गंगाविलास डोंगी गज छपरास्थलाय प्रस्थिता। बिहार स्कूल ऑफ योग इत्यस्य अथ विक्रमशिला विश्वविद्यालय चापि भ्रमणं करिष्यन्ति। इति वार्ताः।